नमस्ते। अद्यतनपञ्चाङ्गं विश्वावसु संवत्सरः दक्षिणायनं शरदृतुः आश्विनमासः शुक्लपक्षः पूर्णिमातिथिः उत्तरभाद्रपदनक्षत्रं सोमवासरः। सूक्तिः अल्पाक्षररमणीयं यः कथयति निश्चितं स खलु वाग्मी। He who conveys his message charmingly in a few words is indeed an orator. अद्यतनकथा कति काकाः सन्ति। रामः तेनालीग्रामतः आगतः। अतः सः तेनालीरामः इति प्रसिद्धः। विजयनगरसाम्राज्यस्य सम्राट् कृष्णदेवरायः तस्य आस्थाने तेनालीरामः सचिवः। तेनालीरामः चतुरः। एकदा महाराजः रामस्य चातुर्यं परीक्षितुम् इच्छति। महाराजः पृच्छति, राम, वदतु, अस्माकं राज्ये कति काकाः सन्ति? तेनालीरामः वदति, महाराज, एतस्य उत्तरं तु सरलम् अस्ति। अद्य शनिवासरः। आगामिशनिवासरे अहं काकान् गणयित्वा उत्तरं वदामि। महाराजः ज्ञापयति, प्रश्नस्य उत्तरे दोषः अस्ति चेत् शिरश्छेदः एव दण्डः। तेनालीरामः चिन्ताक्रान्तः। सप्ताहः एवमेव गच्छति। शनिवासरे प्रातःकाले तेनालीरामः राजसभाम् आगच्छति। महाराजः पृच्छति, भो राम, मम प्रश्नस्य उत्तरं ज्ञातवान् वा इति। तेनालीरामः मन्दहासेन वदति, हे राजन्, अतीव कष्टेन अहं सर्वेषां काकानां गणनां कृतवान्। अस्माकं राज्ये 1,05,000,523 काकाः सन्ति। कृष्णदेवरायः आश्चर्यचकितः। सः वदति, मम भटाः पुनः गणयन्ति। काकाः न्यूनाः अस्ति चेत् भवान् शिरश्छेदार्थं सिद्धः अस्ति किम्? तेनालीरामः मन्दहासेन उत्तरति, शिरश्छेदः किमर्थं राजन्? काकाः न्यूनाः सन्ति चेत् केचन काकाः बान्धवान् द्रष्टुं प्रवासे गतवन्तः इति चिन्तयतु। महाराजः किञ्चित् क्रोधेन वदति, काकाः अधिकाः सन्ति चेत् भवतः शिरश्छेदः भविष्यति, सिद्धः भवतु। तेनालीरामः पुनः हसन् विनम्रतया वदति, राजन्, भटाः अधिकान् काकान् पश्यन्ति चेत् अन्यराज्यतः बान्धवाः अस्माकं काकान् द्रष्टुम् आगतवन्तः इति चिन्तयतु। महाराजः क्रोधं त्यजति। तेनालीरामस्य चातुर्यं दृष्ट्वा सन्तुष्टः भवति। पारितोषकानि दत्त्वा सम्मानं कृतवान्। नीतिः अनायासेन समाधानं बुद्ध्या शक्यते। कथा अवगता वा? प्रश्नः रामः तेनालीरामः इति किमर्थं प्रसिद्धः? रामः तेनालीरामः इति किमर्थं प्रसिद्धः? विजयनगरसाम्राज्यस्य सम्राट् कः? विजयनगरसाम्राज्यस्य सम्राट् कः? महाराजस्य प्रश्नः कः? महाराजस्य प्रश्नः कः? तेनालीरामः कति काकाः सन्ति इति उत्तरं दत्तवान्? तेनालीरामः कति काकाः सन्ति इति उत्तरं दत्तवान्?
महाराजः पृच्छति, काकाः न्यूनाः सन्ति चेत् किं करोति? तेनालीरामः एतस्य प्रश्नस्य उत्तरं किं दत्तवान्? महाराजः पृच्छति, काकाः न्यूनाः सन्ति चेत् किं करोति? तेनालीरामः एतस्य प्रश्नस्य उत्तरं किं दत्तवान्? महाराजः पुनः पृच्छति, काकाः अधिकाः सन्ति चेत् किं करोति? तेनालीरामः एतस्य प्रश्नस्य उत्तरं किं दत्तवान्? महाराजः पुनः पृच्छति, काकाः अधिकाः सन्ति चेत् किं करोति इति। तेनालीरामः एतस्य प्रश्नस्य उत्तरं किं दत्तवान्? कथायाः नीतिः का? कथायाः नीतिः का? धन्यवादः।